दशकं 11 ब्रह्मनारद संवादम्। श्रीनारद पद्मजमेकताः पितस्त्वया सृष्टमिदं जगत् किं विष्णुना वा गिरिशेन वा किम् अकर्तृकं वा सकलेश्वरः कः इति ऋतोजःसुतमाह साधु पृष्टं त्वया नारद मां शृणु त्वं विभाति देवी खलु सर्वशक्तिस्वरूपिणी सा भुवनस्य हेतुः एकं परं ब्रह्म सदद्वितीयम् आत्मेति वेदान्तवचोऽपिरुक्ता न सा पुमान् स्त्री च न निर्गुणा सा स्त्रीत्वं च पुंस्त्वं च गुणैर्ददाति सर्वं तदा वास्यमिदं जगत् सा जाता न सर्वं तत एव जातं तत्रैव सर्वं च भवेत् प्रलीनं सैवाखिलं नास्ति च किञ्चनान्यत् गौणानि चान्तःकरणेन्द्रियाणि सा निर्गुणा वाङ्मतिगोचरा च सा स्तोत्रमन्त्रैः सगुणा महद्भिः संस्तूयते भक्तविपन्निहन्त्री सुधा समुद्रे वसतीयमार्या द्वीपे विचित्राद्भुतशक्तियुक्ता सर्वं जगत् यद्वशकं वयं च त्रिमूर्तयो नाम यदाश्रिता स्मः तद्दत्तशक्तित्रयमात्रभाजः त्रिमूर्तयः पुत्र वयं विनीताः तदाज्ञया साधु सदापि कुर्मो ब्रह्माण्डसर्गस्थितिसंहृतिश्च दैवेन मूढं कविमातनोति सा दुर्बलं तु प्रबलं करोति पङ्गुं गिरिं लङ्घयते च मूकं कृपावती च तनुते सुवाचं यत्किञ्चिदज्ञायि मया महत्त्वं देव्यास्तदुक्तं तव संग्रहेण सर्वत्र तद्वर्णय विस्तरेण विदत्स्व भक्तिं हृदये जनानाम् इति ऋतोजेन मुनिप्रसन्नस्तव प्रभावं करुणार्द्रचित्ते व्यासं ततान्यां च यथोचितं स प्रबोधयामास पवित्रवाग्भिः न मे गुरुस्त्वच्चरितस्य वक्ता न मे मतिस्त्वत्स्मरणैकसक्ता अवाच्य वक्ताहमकार्यकर्ता नमामि मातश्चरणाम्बुजं ते। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। दशकं 12 उदत्य जननम्। पुरा द्विजः कश्चन देवदत्तो नाम प्रजार्तं तमसा समीपे कुर्वन्मखं कोऽपि लशापवाचा लेभे सुतं मूढमनन्तदुःखः उदत्य नामाववृते स बालो मूढस्तु दृष्टं न ददर्श किञ्चित् श्रुतं न शुश्राव जगादनैव पृष्टो न च स्नान जपाति चक्रे इतस्ततोडन् समवाप्तगङ्गो जले निमज्जन् प्रपिबंस्तदेव वसन्मुनीनामुडजेषु वेदमन्त्रां च शृण्वन् स दिनानि निन्ये क्रमेण सत्सङ्गविवृद्धसत्त्वः सत्यव्रतः सत्यतपश्च भूत्वा नासत्यवाक्त्वत्कृपया समूढोऽपि उन्मीलितान्तर्नयनो बभूव कुलं पवित्रं जननी विशुद्धा पिता च सत्कर्मरतः सदा मे मया कृतं नैव निषिद्धकर्म तथापि मूढोऽस्मि जनैश्च निन्त्यः जन्मान्तरे किं नो कृतं मयागं
किं वा न विद्यार्थिजनस्य दत्ता ग्रन्थोऽप्यदत्तः किमु पूज्य पूजा कृता न किं वा विधिवन्न जाने नाकारणं कार्यमिदीर्यते हि दैवं बलिष्ठं दुरतिक्रमं च ततोऽत्र मूढो विफलीकृतोऽस्मि वन्त्यध्रुवन्निर्जलमेघवच्च इत्यादि सञ्चिन्त्य वने स्थितः स कदाचिदेकं रुधिराप्लुताङ्गं बीभत्सरूपं किटिमेष पश्यन्नय्यय्य इत्युत्स्वनमुच्चचार शरेण विद्धः स किरीर्भयार्तः प्रवेपमानो मुनिवासदेशे अन्तर्निकुञ्चस्य गतश्च तैवात् अदृश्यतामापभयार्तिहन्त्री विना मकारं च विना च भक्तिमुच्चार्य वाग्बीजमनुं पवित्रं प्रसन्नबुद्धि कृपया तवैष बभूव दूरीकृतसर्वपापः नाहं कविर्गानविचक्षणो न नटो न शिल्पादिषु न प्रवीणः पश्यात्र मामूढमनन्यबन्तुं प्रसन्नबुद्धिं कुरु मां नमस्ते। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। दशकं 13 उदत्य महिमै। अतागतः कच्चिदधिज्यधन्वा मुनिं निषादः सहसा जगाद त्वं सत्यवाग्ब्रूहि मुने त्वया किं दृष्टः किटिः सायकवित्तदेहः दृष्टस्त्वया चेद्वद सूकरक्व कथो न वा दृश्यत किं मुनीन्द्रः अहं निषाद खलु वन्यवृत्तिर्ममास्ति दारादिकपोष्यवर्गः श्रुत्वा निषादस्य वचो मुनिः स तूष्णीं स्थितः चिन्तयति स्म गाढं वदामि किं दृष्ट इतीर्यते चेत् हन्यादयं तं मम चाप्यगं स्यात् सत्यं नरं रक्षति रक्षितं चेत् असत्यवक्ता नरकं व्रजे च सत्यं हि सत्यं सदयं न किञ्चित् सत्यं कृपाशून्यमिदं मतं मे एवं मुने चिन्तयत स्वकार्यव्यग्रो निषादः पुनरेव मूचे दृष्टस्त्वया किं स किटिर्न किं वा दृष्टः स शीघ्रं कथयात्र सद्यं मुनिस्तमाहात्र पुनः पुनः किं निषाद मां पृच्छसि मोहमग्नः पश्यन्न भाषेत न च ब्रुवानः पश्येदलं वाग्भिरवेहि सत्यम् उन्मादिनो जल्पनमेददेवं मत्वा निषादः सहसा जगाम नासत्यमुक्तं मुनिना न कोलो हतश्च सर्वं तव देवि लीलाः द्रष्टा परं ब्रह्म तदेव च स्यात् इति श्रुतिप्राह न भाषते सः सदा ब्रुवानस्तु न पश्यतीतम् अयं हि सत्यव्रतवाक्यसारः भूयः ससारस्वत बीजमन्त्रं चिरं जपन्ज्ञाननिधिः कविश्च वाल्मीकिवत् सर्वदिशि प्रसिद्धो बभूव बन्धून् समतर्पयश्च स्मृता नता देवी सुपूजिता वा श्रुता नुता वा खलु वन्दिता वा ददासि नित्यं हितमाश्रितेभ्यः कृपार्त्रचित्ते सततं नमस्ते। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। दशकं 14 सुदर्शनकथै भरद्वाजाश्रम प्रवेशम्।
राजा पुरासीत् किल कोसलेषु धर्मैकनिष्ठो ध्रुवसन्धिनामा आस्तां प्रिये अस्य मनोरमा च लीलावती चेति दृढानुरक्ते मनोरमा सूतसुदर्शनाख्यं कुमारकं शत्रुजितं च सान्या संवर्धयं स्तौ मृगया विहारी वने नृपोहा हरिणा हतोऽभूत् विचिन्तयन् राजकुलस्य वृत्तं तज्ज्येष्ठपुत्रस्य सुदर्शनस्य राज्याभिषेकाय गुरुर्वसिष्ठः चकारमन्त्रं सचिवैः समेतः मातामहः शत्रुजितो युधाजित् अभ्येत्य सत्यो मितवीर्यशाली राज्ये स्वदौहित्रमिहाभिषिक्तं कर्तुं कुबुद्धि कुरुते स्म यत्नं मनोरमाया अभिवीरसेनः पिताप्युपेत्याशुरुरोध तस्य यत्नं बली स्वस्वसुधासु अभिषेकैकबुद्धि खलु तावभूतां कृत्वा विवादं च ततो नृभौ द्वौ कोरं रणं चक्रदुरितरोषौ युधाजिता तत्र तु वीरसेनो दैवात् हतोऽभूत् हरिणा करीव राज्येऽभिषिक्तः खलु शत्रुजित् स बालस्ततोऽयं रिपुभित् युधाजित् दौहित्रराज्यं सुखमेकनाथः शशास वज्रीव दिवं महेशी पत्युः पितुश्चापि मृतेरनाथा भीता विदळ्लाभिदमन्त्रियुक्ता मनोरमा बालसुता त्वरण्ये ययौ भरद्वाजमुनिं शरण्यं तपोनिधिर्दीनजनानुकम्पी ज्ञात्वा मुनिस्तां ध्रुवसन्ति पत्नीम् उवाच वत्से वसनिर्भयैव तपोवनेत्रास्तु शुभं तवेति अल्पोऽप्युपेक्ष्यो नरिपुर्नरोगोऽपि एवं स्मरन्नाशु नृपो युधाजित् तां हर्तुकामः स सुतां महर्षेः प्रभाश्रमं मन्त्रिवरेण साकं न मानितस्तेन तपस्विना स मनोरमां नैव सुतं च लेभे प्रहर्तुकामोऽपि मुनिं स मन्त्रिवाचा निवृत्तः श्रुतकौशिकोऽभूत् एवं मुनिस्तां स सुधां ररक्ष भीतोऽस्मि संसारयुधाजितोऽहं न मे सहायोऽस्ति विना त्वयैष स नूपुरं ते चरणं नमामि। ओम श्रीमात्रे नमः। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। दशकं 15 सुदर्शनकथै देवी दर्शनम्। एवं तवैव कृपया मुनिवर्य शीतछाया श्रुतो हतभयः स सुदर्शनोऽयं वेदध्वनिश्रवणभूतहृताश्रमान्ते सम्मोदयन्मुनिजनान् ववृधे कुमारः आबाल्यमेष मुनिबालकसङ्गमेन क्लीं क्लीमितीश्वरि सदा तव बीजमन्त्रं तत्रोचचार कृपयास्य पुरः कदाचित् आविर्बभूवितनतं तमभाषताश्च। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। प्रीतास्मिते सुतजगज्जननीमवेहि मां सर्वकामवरदां तव भद्रमस्तु। चन्द्राननां शशिकलां विमलां शुभाहोः काशीश्वरस्य तनयां विधिनोद्वहत्वं नष्टा भवेयुरचिरेण तवारिवर्गा राज्यं चयैरपहृतं पुनरेष्यसि त्वं मातृद्वयेन सचिवै च समं स्वधर्मान् कुर्या सदेति समुदीर्य तिरोददात। स्वप्ने त्वया शशिकला कथिता स्थिभारद्वाजाश्रमे प्रतितकोसलवंशजातः
धीमान् सुदर्शन इति ध्रुवसन्धिपुत्र येनं पतिं वृणुतवास्तु शुभं सदेति स्वप्नानुभूतमनृतं किमृतं न वेति सुप्तोतितातुमदिमत्यपि न व्यजानात् पृष्ठात् सुदर्शनकथां सुमुखी द्विजात्सा श्रुत्वानुरक्तहृदयैव बभूव देवी ज्ञात्वा सुबाहुरितमाकुलमानसस्ताम् अस्मान् निवर्तयितुमाशु सहेष्टपत्न्या कृत्वा प्रयत्नमखिलं विफलं च पश्यन् इच्छा स्वयंवरविधिं हितमेव मेने कच्चित् कदाचन सुदर्शनमेत्य विप्रः प्राहागतः शशिकलावचसाहमत्र सा त्वां प्रवीति नृपपुत्र जगज्जनन्या वाचा वृतोऽसि पतिरस्मि तवैव दासी अत्र गता नृपतयो बहवस्त्वमेत्य तेषां सुधीरमिषतां नयमां प्रियां ते एवं वधूवचनमानयतां सुशीलां भद्रं तवास्त्विदमुदीर्य जगाम विप्रः स्वप्ने च जाग्रति च पश्यति भक्तवर्यः त्वां सन्ततं तव वचो मधुरं शृणोति ऐश्वर्यमाशु लभतेऽपि च मुक्तिमेति त्वद्भक्तिमेव मम देहि नमो जनन्यै अम्बा शाम्भविचन्द्रमौलिरबला पूर्णा उमा पार्वती काली हैमवती शिवा त्रिनयना कात्यायनी भैरवी सावित्री नवयौवना शुभकरी साम्राज्यलक्ष्मीप्रदा चित्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी ॐ श्रीमात्रे नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते दशकं 16 सुदर्शन विवाहम् श्रुत्वा वधूवाक्यमरं कुमारो हृष्टो भरद्वाज मुनिं प्रणम्य आपृच्छ्य मात्रा सह देवी स त्वां स्मरन् रतेनापपुरं सुबाहोः स्वयंवराहुतमहीभुजां सभां प्रविष्टो हतपीर्निषन्नः कन्याकलापूर्णसशित्वसाविति आहुर्जनास्तामपि वीक्षमानाः वधूश्च तद्दर्शनवर्तितानुरागा स्मरन्ति तव वाक्यसारं सभां नृपाणाम् अजितेन्द्रियाणां न प्राविशत् सा पितृचोदितापि शङ्काकुलास्ते नृवरा बभूवुर् उच्चैर्युदाजित् कुपितो जगाद मादीयतां लोकहितानभिज्ञा वधूरशक्ताय सुदर्शनाय बालोऽयमित्येष मयाश्रमे प्रागुपेक्षितः सोऽत्र रिपुत्वमेति मायं च वद्वा व्रियतां वृतच्छेत् हन्यामिमं तां च हरेयमाशु श्रुत्वा युधाजित् वचनं नृपाला हितैषिणः केचिदुपेत्य सर्वं सुदर्शनं प्रोचुरतापि धीरः स निर्भयो नैव चचाल देवी एकत्र पुत्री च सुदर्शनश्च युधाजितन्यत्र बली सकोपः तन्मध्ये गोमंक्षु नृपः सुबाहुर्भक्ताञ्जलि प्राह नृपान् विनम्रः नृपावचो मे शृणुते बाला नायाति पुत्री मम मण्डपेऽत्र तत्क्षम्यतां स्वोत्र नयाम्यहं तां यादात्यवो विश्रममन्तिराणि गतेषु सर्वेषु सुदर्शनस्तु त्वां संस्मरन् मातृहितानुसारी सुबाहुना तन्निशितेन दत्तां वधूं यथा विद्युद्वाह देवी प्रातर्युदाचेत् प्रफुल्लो विवाहवार्तां निशम्यातरुषा ससैन्यः सुदर्शनं मातृवधूसमेतं
यात्रोन्मुखं भीमरवोरुरोध ततोरने घोरतरे सुबाहुः क्लीं क्लीमिदीशानि समुच्चचार तत्र विरासि समराङ्गने त्वं सिंहादिरूढा स्वजनार्तिहन्त्री त्वन्नाम गायन् कथयन् गुणांस्ते त्वां पूजयं चात्र नयामि कालं स्वप्नेऽपि दृष्टा न मया त्वमम्बे कृपां कुरु त्वं मयि ते नमोऽस्तु। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। दशकं 17 सुदर्शन कोसल प्राप्ति। युधाजितं शत्रुजितं च हत्वा रणाङ्गनस्तानुदिभिः प्रसन्ना सुबाहुमुग्याननुगृह्य भक्तान् सर्वेषु पश्यत्सु तिरोददात। पृष्टो नृपान् प्राह सुदर्शनस्तान् दृष्टा भवद्भिः खलु सर्वशक्ता या निर्गुणा योगिभिरप्यदृश्या दृश्या च भक्तैः सगुणा विनीतैः या राजसीतं सृजतीव शक्तिः या सात्विकी पालयतीव विश्वं या तामसी संहरतीव सर्वं सद्वस्तु सैवान्यदसत्समस्तं भक्तार्तिहन्त्री करुणामयी सा भक्तदृहां भीतिकरी प्रकामं वसन् भरद्वाज तपोवनान्ते चिराय मात्रा सहतां भजेऽहं तामेव भक्त्या भजतेह भुक्तिमुक्तिप्रदामस्तु शुभं सदा वः श्रद्वेदमानम्रमुखास्ततेति सम्मन्त्रय भूभाच ततो निवृत्ताः। सुदर्शनो मातृवधू समेतः सुबाहुमापृच्य रथाधिरूढः पुरीमयोध्यां प्रविशन् पुरेव सीतापतिस्तोषयति स्म सर्वान् लीलावतीं प्राप्य विमातरं च नत्वा विषन्नां हतपुत्रतातां सदुक्तिभिः कर्मगति प्रबोध्य स सान्त्वयामास महेशि भक्तः जनेषु पश्यत्सु सुदर्शनोऽत्र त्वां पूजयित्वा गुरुणाभिषिक्तः राज्ये त्वदीयं गृहमाशु कृत्वा पूजाविधानाति च संवृतत्त तस्मिन् नृपे त्वत्सतनानि कृत्वा जना प्रतिग्राममपूजयंस्त्वां काश्यां सुबाहुश्च तथा करोते सर्वत्र पेतुः करुणाकटाक्षाः न कर्मणा न प्रजया धनेन न योगसाङ्ख्यादिविचिन्तया च न च व्रतेनापि सुखानुभूतिः भक्त्यैव मर्त्यः सुखमेति मातः नाहं सुबाहुश्च सुदर्शनश्च न मे भरद्वाज मुनिः शरण्यः गुरुः सुहृद्बन्धुरपि त्वमेव महेश्वरी त्वां सततं नमामि। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। दशकं 18 रामकथै। सूर्यान्वये दाशरथी रमेशो रामाभितोऽभूत् भरतोऽथ जातः ज्येष्ठानुवर्ती खलु लक्ष्मणश्च शत्रुघ्ननामापि जगद्विधात्री विमातृवाक्योजितराज्यभोगो रामः स सीतः सह लक्ष्मणश्च चरञ्जडावल्कलवानरण्ये गोदावरीतीरमवापदेवी तं वञ्चयन् रावणयेत्यमायी जहार सीतां यतिरूपधारी रामस्य पत्नी विरहातुरस्य श्रुत्वा विलापं वनमप्यरोदीत्
श्रीनारदोऽप्येत्य जगात रामं किं रोदिषि प्राकृतमर्त्यतुल्यः त्वं रावणं हन्तुमिहावतीर्णो हरिः कथं विस्मरसीदमार्य कृते युगे वेदवतीति कन्या हरिं श्रुतिज्ञापतिमाप्तुमैच्छत् सा पुष्करद्वीपगता तदर्थं एकाकिनीति व्रतपच्चकार श्रुतादयो भूतशरीरिवाक्ते हरिपतिर्भाविनि जन्मनि स्यात् निशम्य तत् दृष्टमनस्तथैव कृत्वा तपस्तत्र निनाय कालं तां रावणः कामशरार्तितः सन् चकर्ष च स्तवनेन देवीं प्रसाद्य कोपारुणलोचनाभ्यां निरीक्ष्य तं निश्चलमाततान् शशापतं च त्वमरे मदर्ते स बान्धवो राक्षसनङ्क्ष्यसीति स्वं कौनपस्पृष्टमशुद्धदेहं योगेन सद्यो विजहौ सती सा जाता पुनः सा मिथिलेशकन्या काले हरिं त्वां पतिमापदैवात् स हन्यतां सद्वरमाशरेन्द्रः तन्नाशकालस्तु समागतश्च तदर्थमाराधय लोकनाथां नवाहयज्ञेन कृतोपवासः प्रसाद्यतामेव सुरानराश्च कामान् लभन्ते शुभमेव ते स्यात् इत्यूचिवांसं मुनिमेव राम आचार्यमाकल्प्य स लक्ष्मणस्त्वां सम्पूज्य सुस्मेरमुखीं व्रतान्ते सिंहादिरूढां च पुरो ददर्श भक्त्या नतं तं धृतमातराम हरिस्त्वमंशेन मदाज्ञयैव जातो नरत्वेन दशास्य हत्यै ददामि तच्छक्तिमहं तवेह श्रुत्वा तवोक्तिं स हनुमदात्यैः साकं कपीन्द्रैः कृतसेतुबन्धः लङ्कां प्रविष्टो हतरावणाद्यः पुरीमयोध्यामगमत् स सीतः हा देवि भक्तिर्नहि मे गुरुश्च न चैव वस्तु ग्रहणे पटुत्वं सत्सङ्गदिच्छापि न ते पतन्तु कृपाकटाक्षा मयि ते नमोऽस्तु। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। दशकं 19 பூமியின் துக்கம். पुराधर दुर्जन भारदीना समं सुरभ्या विभुतैश्च देवी विधिं समेत्य स्वदशामुवाच स चानयत् क्षीरपयोनिधिं तान् स्तुतो हरिपद्मभवेन सर्वं ज्ञात्वा किलान् साञ्चलिबन्धमाह ब्रह्मन् सुरानैव वयं स्वतन्त्रा दैवं बलीय किमहं करोमि दैवेन नीत खलु मत्स्य कूर्मकोलादिजन्मान्यवशोऽहमाप्तः नृसिंहभावादतिभीकरत्वं हयाननत्वात् परिहास्यतां च जातः पुनर्दाशरथिश्च दुःखात् दुःखं गतोऽहं विपिनान्तचारी राज्यं च नष्टं दयिता हृता मे पिता मृतोः प्लवगा सहायाः कृत्वा रणं भीममरिं निहत्य पत्नीं च राज्यं च पुनर्गृहीत्वा दुष्टापवादेन पतिव्रतां तां विहाय दुर्यशसाभिषिक्तः यते स्वतन्त्रोऽस्मि ममैव मार्तिः न स्यात् वयं कर्म कलाभबत्ताः सदा विमायावशगास्ततोऽत्र मायादिनाथां शरणं व्रजामः इति ऋतैर्भक्तिविनम्रशीर्षैः
निमीलिताक्षैर्विभूतैः स्मृता त्वं प्रभादसन्त्येव जपासुमाङ्गी तमोनिहन्त्री च पुरस्थितात् जाने दशाम्बो वसुदेवपुत्रो भूत्वा हरिर्दुष्टजनान् निहन्ता ददर्तशक्तिरहमस्य दत्याम् अंशेन जायेय च नन्दपुत्री यूयं च साहाय्यममुष्य कर्तुम् अंशेन देवादयिता समेताः जाये त्वमुर्व्यां जगतोऽस्तु भद्रम् एवं विनिर्दिश्य तिरोददात विचित्रदुष्टासुरभावभारनिपीडितं मे हृदयं महेशी अत्रावतीर्येदमपाकुरु त्वं माता हि मे ते वरदे नमोऽस्तु। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। दशकं 20 देवकी पुत्रवधम्। अतोरुपुण्ये मथुरापुरे तु विभूषिते मौक्तिकमालिकाभिः श्रीदेवकी शौरिविवाहरङ्गे सर्वैः श्रुतं व्योमवचस्फुटार्थम् अवेहि भो देवकनन्दनायाः सुतोष्टमः कंस तवान्तकः स्यात् श्रुत्वेदितां हन्तुमसिं ददानः कंसो निरुद्धो वसुदेवमुख्यैः अताः शौरी शृणु कंसपुत्रान् ददामि ते स्या शपथं करोमि एतत् वचो मे व्यभिचर्यते चेत् मत्पूर्वजाता नरके पतन्तु। श्रद्धाय शौरेर्वचनं प्रशान्तः तां देवकीं भोजपतिर्मुमोच सर्वे च तुष्टा यदवो नगर्यां तौ दम्पती सोषतुरातमोदं काले सती पुत्रमसूततातः कंसाय निःशङ्कमदात्सुतं स्वं हन्तानमेयं शिशिरित्युदीर्य तं प्रत्यदात् भोजपतिश्च तस्मै अदाशु भूभारविनाशनाख्य त्वन्नाटकप्रेक्षणकौतुकेन श्रीनारद सर्वविदेत्य कंसम् अदृश्यहासं सकलं जगाद त्वं भूपदैत्य खलु कालनेमिः जगत्प्रसिद्धो हरिणा हतश्च ततोऽत्र जातोऽसि सुराहरिश्च त्वां हन्तुमिच्छन्त्यधुनापि शत्रुं देवास्तदर्थं नररूपिणोऽत्र व्रजे च जाता वसुदेवमुख्याः नन्दादयच्च त्रिदशायिमेन विस्रम्भनीया न च बान्धवास्ते त्वं व्योमवाणीं स्मर देवकस्य पुत्र्या सुतेषु अष्टमतां गतः सन् स त्वां निहन्ता हरिरेव शत्रुः अल्पोऽपि नोपेक्ष्य इतीर्यते हि सर्वात्मजानां नृपमेलने स्याः सर्वेष्टमास्यु प्रथमे च सर्वे मायाविनं विद्धि हरिं सदेति गते मुनौ क्रोधमियाय कंसः स देवकी सूनुमरं जगान कारागृहे तां पतिमप्यपद्नात् तयोः सुतान् षट्कलु जातमात्रान् हत्वा कृतं स्वं हितमेव मेने कायेन वाचा मनसेन्द्रियैर्वा मा जातु पापं करवाणि देवी ममास्तु सत्कर्म रतिप्रियस्ते भवानि भक्तं कुरु मां नमस्ते। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते।